विष्णुवर ओम विश्वं विष्णुवर वर्षत्कारो भूतो वैभवत् प्रभुः भूत भूतकृद्भूतभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहो वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतादिर्निधिर्व्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्वष्टा स्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्ति कुब्धामं पवित्रं मण्डलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतिरात्मवान् सुरेशशरणं शर्म ईश्वरेता प्रजा भवः अहं संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वादिरुच्यतः वृषाकपरिमेयात्मा सर्ववियोग विनिस श्रुतः सर्व वसुर्वसुमना सत्य समात्मा संमित समः अमोघ पुंडरीकाक्षो विश्वकर्मा वृषा कृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिश्रवः अमृतशाश्वतस्थाणुर्वरारोहो महातपः रुद्रो सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो विदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दुष्ट चतुर्भुजः भ्राजिर्ष्णु भोजनशोक्ता भोक्ता सहिष्णुर्जना जगदादिजः अनघो विजयो नेता विश्वयोनि पुनर्वसु उपेन्द्रो वामन प्रांशुरमोघ शुचिरार्जितः अतीन्द्रः संग्रहः सर्गो धूतात्मा नियमो यमः वेदो वेद सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश वपुः श्रीमान् अमेयात्मा महादृक् महेश्वासो महिर्भर्ता श्रीनिवासः सताङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर मनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सूतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंह संधाता सन्निधा स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामो सत्य सत्य पराक्रमः निमिषो निमिष सरस्रग्वी वाचस्पति रुदा गुरु ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः सवर्तको वह्निर् अनिलो धरणीधरः सुप्रदास प्रसन्नात्मा विश्वभृग् विभुः सत्कर्ता सत्कृतः साधुर्जहन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छिः सिद्धार्थ सिद्ध संकल्प सिद्धि साधनः वृषाहि वृषभो विष्णुर्वृषभ पर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः
सुभुजो दुर्धरो वाग्मी महेंद्रो वसुदो वसुः नैकरूपो बहुद्रूप क्षितिविष्टि प्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः सद्दस्वष्टाक्षरो मन्नश्चन्द्राशुर्भास्कर द्युतिः अमृतांशुद्धो भानुः शशिबिन्दुसुरेश्वरः औषधं जगतः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कम कामः कृत्कान्त कामप्रद प्रभुः युग कर गा युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् नन्दजितः इष्टो विशिष्टशिष्टेश शिखण्डी नुहुषो वृषः क्रोधा क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राणदो वासवानुजः अपानिधिरनिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दधरो दूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेव पुरन्दरः अशोकस्तारणस्तारः शूरशौरी जनेश्वरः अनुकूलशतावर्त पद्मिनी भेक्षणः पद्मनाभो हृदि नन्दाक्ष पद्मगर्भशरीरभृत् महर् महर्दीर् वृद्धात्मा महाक्षो गरुडाध्वजा अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवस्यौगणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धि परम स्पष्टः शुभेक्षणः रामो विरामो वीरजो मार्गो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणद प्रणव प्रथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वैरुधोक्षजः ऋतुः सुदर्शनकाल परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावरस्थाणु प्रणाम बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः सविष्टो भूधर्मयूपो महामख नक्षत्रनेमि नक्षत्री क्षमः समीहनः यज्ञैज्यो महेज्यश्च ऋतुः सत्रं सताङ्गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुभुषः सुपदः सुहृतः मनोहरो चित्तक्रोधो वीरबाहुर्विदारणः स्वावशो व्यापी नैकात्मा नैककृत वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सतसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्ष्मणः गभस्तिनेमि संस्तवस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूतगुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूता कपीन्द्रो भूरिदाक्षिणः सोमपो मृतमस्तोम पुरजित्पुरुषोत्तम सत्तमः विनयो विजय सत्यदो दाशः सात्वतापतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदरोधिशयोद्धतकः अजो महार्ह संभाव्यो जिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः
महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिपदस्ति दशाध्यक्षो महा महावराहो गोविंद सुषेण कनकाद्गतिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदासाङ्गो जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली महायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुन्दवा खण्डपरशुर् दारुणो द्रविणप्रदः दिविस्पृस्वर्गव्या व्यासो वाचस्पति योनिजः निवारणं भेषजं विषकं पुच्छं शान्तो निष्ठो शान्तिपरायणः शुभाङ्गशान्तिदसृष्टा कुमुदकुवलेश्वयः गोहितो गोपीर्तो तोर्गोक्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमाल्लोकश्रेयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वचक्षुर अनिश्च शाश्वत स्थिरः भूषयो भूषणो विशोकशोकनाथनः नाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युत्नो मितविक्रमः कालनेमि निहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालक कामिकान्तकृतागमः अनिर्देश वपुर्विष्णुर्विरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविद् विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महायज्वा महायज्ञो महाहविः स्तव्यप्रिय स्तोत्रं स्तुतिस्तोता रणप्रियः पूर्णप्रियता पुण्यकीर्तिर्नामयः मनोजवस्तितीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्सुयामुनः भूतवासु वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिशताननः एकोनैकसवक्तः किं यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गतिः विरहाविषमशून्यो भूताशिरचलच्छलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो ऋषुदितधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्ता निवृत्तात्मा विजयो दुरति विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतस्तुवन्तुर्वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः
उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महावृदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दः पर्जन्य पावनो निलः अमृताशोऽमृतपूवपुः सर्वज्ञः सर्वतोमुखः सुलभः शत्रुतापनः न्यग्रोदोदुम्बरो श्वत्य निषूदनः सहस्रार्चिः सप्तजितः सप्तैधा सप्तवाहनः अमूर्तिरनघो चित्यो भयकृद्भयनाशनः अणुर्ब्रह्म अणुर्बृह कृष्ठलो सुलो गुणभूर्निर्गुणो महान् स्वधृतस्वास्य प्रग्वंशो वंशवर्धनः भारभूत्कृतितो योगी योगिशः सर्वकामदः आश्रमश्रमणश्यामः सुपर्णो वायुवाहनः धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः विप्राय प्रियार्होर्ह प्रियकृतिवर्धनः विहाय विहाय सगतिर्ज्योतिः सुरुचिर्भूत विभुः रवि रविर्विरोचनः सूर्य सविता रविलोचनः अनंतो भूतभोक्ता सुखदो नैकजो ग्रजः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भूतः सनातनं कपिरपेयः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्रकुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगशब्दासः श्रीशिरः शर्वरीश्वरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो विद्भय पुण्यश्रवणकीर्तनः उत्तराणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्री जितमन्युर्भयापहः चतुरस्रोगभिरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपरः आधारनीलयो धाता पुष्पः प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणवप्रणः प्रमाणं प्राणनिलयं निलय प्राणभूता प्राणजीवनः तत्त्वं तद्विद्येकात्मा जन्म मृत्युजरातिगः भूर्वस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञागो यज्ञवाहनः यज्ञभृद्यज्ञकृद्नि कुध्यग्नि यज्ञसाधनः यज्ञात् कृत्यज्ञगृह्यं गुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिशपापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहणायुधः शारङ्गभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहणायुधः सर्वप्रहणायुध ओम इति ओम नमो